ಎಲ್ಲರಿಗೂ ನಮಸ್ಕಾರ ಈ ದಿನ ನಾನು ಶ್ರೀ ಭಗವತ್ಪಾದ ಶ್ರೀ ಶಂಕರಾಚಾರ್ಯ ವಿರಚಿತ ಶ್ರೀ ಸೌಂದರ್ಯ ಲಹರಿಯ ಎಂಟನೆಯ ಭಾಗವನ್ನು ಪ್ರಸ್ತುತಪಡಿಸ್ತಾ ಇದ್ದೇನೆ ಕಲಿಯಲು ಇಚ್ಛೆ ಇರುವವರು ಇದರೊಂದಿಗೆ ಹಾಡಿ ಕೇಳಿ ಕಲಿಯಬಹುದು ಕರಾಣ कथय कथयामः कथमुमे कयाचित्त्वा साम्यं भजतु कलया हन्तकमलं यदि क्रीडलक्ष्मी चरणतललाक्षारसचरणं समं देवी स्कन्दद्विपवदनपीतं स्तनयुगं तवेदं नः खेदम् प्रस्नुतमुखं यदा लोक्याशङ्का शङ्का कुलितहृदयो हासजनकः स्वकुम्भौ हे रम्भः परिभृशति हस्तेन झटिति अमु वक्षोजो अमृतरसमाणिक्यकुतुपौ न सन्देहस्पन्दो नगपतिपताके मनसि नः पिबन्तौ तौ यस्मात् अविधितवधू सङ्गरसिकौ द्विरदवदन क्रौञ्चदलनौ वहत्यम्भस्तम्बे रमदनुजकुम्भप्रकृतिभिः समारब्धा मुक्तामणिभिः अमलां हारलतिकां कुचाभोगो भोगो बिम्बाधररुचिभिः अन्तःशबलितां प्रतापव्यामीश्रां पुरदमयितुः कीर्तिमिव ते तव स्तन्यं मन्ये धरणिधरकन्ये हृदयतः पयः पारवारः परिवहति सारस्वतमिवा दया द्रविडशिशुरा कवयत् कवीनां प्रौढानाम् अजनिकमनीयः कवयिता हरक्रोधज्वाला वलिभिरवलीडेन वपुष गभीरे तेनाभि सरसि कृतसङ्गो मनसि जहा समुत्तौ स्तौता अचलतनये धूमलतिका जनास्तां जानीते तव जननि रोमावलिरिते यदेतत्कालिन्दी तनुतरतरङ्गाकृतिशिवे कृषे मध्ये जननि तव यद्भाति सुधियां विमर्दादन्योनं कुचकलशयोरन्तरगतं तनूभूतं व्यो मा नाभिं कुहरिणी स्थिरो गङ्गावर्तः स्तनमुकुलरोमावलिलताः कलावालं कुण्डं कुसुमशरते जोहुत भुजः रतेर्लीलागारं किमपि तव नाभिर्गिरिसुते बिलद्वारं सिद्धे गिरिशनयनानां विजयते निसर्गक्षीणस्य स्तनतटभरेण क्लमजुषो न नारी नारीतिलकशनकैस्तृट्यत इवा चिरं ते मध्यस्य त्रुटिततटिनी तीरतरुणा समावस्थास्थेम्नो भवतु कुशलं शैलतनये ऊचो सद्ध्य सिद्ध्यत तटघटि तकूर पास भी दूराओ काशांताओ दौर मूले कनक कलशाभाओ कलयता हा त्रिधान देवी त्रिवली लवली